नमो नमः। ध्वनिः आयाति। ओम गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। परमहर्षस्य विषयः यत् केन्द्रीय संस्कृत विश्वविद्यालयस्य कुलपति वर्याणाम् आदेशेन अस्मिन् वर्षे अमृत महोत्सवम् उपलक्ष्य ये स्वतंत्रता सेनानिनः संस्कृत पृष्ठभूमितः सम्बद्धाः आसन् तेषां कियद् योगदानं वर्तते अस्माकं स्वतन्त्रतायै एतादृशः कार्यक्रमः केन्द्रीय संस्कृत विश्वविद्यालयेन आयोजितः। कार्यक्रमस्य आरम्भे मंगलाचरणस्य परम्परा अनुसृत्य मंगलाचरणाय वेद विभाग मोहन झा वर्यान् आमन्त्रये। हरि ओम स्वस्ति न इंद्रो वृद्धस्रावा स्वस्ति न स्वस्ति नस्तार्क्ष्यो अरिष्टानेमिः स्वस्ति नो बृहस्पतिर्दधातु विश्वानिते जग भद्रांतान्ना आसुवा इदानीं मंगलाचरणं विहितं वेद व्याख्याता वर्येण। अतः परम अस्माकं गुरुवर्याणां मान्यानां कुलपतिवर्याणां कामेश्वर सिंह दरभंगा संस्कृत विद्यालयस्थानां डॉक्टर शशिनाथ झा महाभागानां स्वागताय साहित्य विभागाध्यक्षान् राघव कुमार झा वर्यान् आमन्त्रये। दक्षिणे लक्ष्मणो वज्रस्य वामे च जनकात्मजा पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनं। परमादरणीयाः सभाध्यक्षाः परम पूज्याः कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालयस्य कुलपति पदम् अलङ्कुर्वाणाः अस्माकं गुरुवर्याः मिथिला महीललां भूताः विविध विद्या विद्योतितान्तःकरणाः व्याकरणादि शास्त्र मर्मज्ञाः
विविध शास्त्र शासने प्रशासने लेखने पाठने पठने भाषणे च दक्षाः मिथिला गौरवभूताः डॉक्टर शशिनाथ झा महाशयाः अन्ये च अस्माकं महाविद्यालयीयाः कर्मचारिणः छात्राः भवन्तः जानन्त्येव यद् केन्द्रीय संस्कृत विश्वविद्यालयस्य कुलपतिना बर्थेरी महोदयेन समग्रेऽपि भारते सर्वत्र सर्वेषु परिसरेषु सर्वेषु आदर्श महाविद्यालयेषु शोध संस्थासु च 8 दिनांकतः 15 दिनांकं यावत् स्वतंत्रतायाः अमृत महोत्सवांतर्गता संस्कृतज्ञ वीर स्मृति स्वातंत्र्य वीर स्मृति व्याख्यानमाला समायोजिता वर्तते। एतस्याः व्याख्यानमालायाः उद्घाटनं ह्यः तत्रत्येन कुलपतिना बर्थेरी महोदयेन उद्घाटनं कृतम्। अनन्तरं सर्वासां संस्थानाम् अद्यारभ्य स्वतंत्र रूपेण इयं व्याख्यानमाला भविष्यति। सर्वत्र तत्परम्परायामेव अस्माकं महाविद्यालयेऽपि अद्यारभ्य 15 दिनांकं यावत् विविध विशिष्ट विदुषां विशिष्ट व्याख्यानं प्रतिदिनं भविष्यति। तत्र क्रमे अद्य अस्माकं सम्पूर्णेऽपि भारते प्राचीनतायां द्वितीयं स्थानं भजमानः संस्कृत विश्वविद्यालयः कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालयः वर्तते इति तु भवन्तः जानन्त्येव। तस्यैव महाविद्यालयस्य तस्यैव विश्वविद्यालयस्य कुलपति पदम् अलङ्कुर्वाणाः वर्तन्ते अस्माकं मिथिला गौरवभूताः। अस्माकं गुरुवर्याः डॉक्टर शशिनाथ झा महाभागाः तेषां महानुभावानाम् अद्य विशिष्ट व्याख्यानं वर्तते। तत्र अस्मिन् कार्यक्रमे एतेषां महानुभावानां वयं सर्वे स्वपक्षतः महाविद्यालय पक्षतः सर्वेषां पक्षतः स्वागतं कुर्मः। यद्यपि एतादृशानां महानुभावानां परम पूज्यानां तु स्वागतं पूजनं वा कर्तुं यावत् सामर्थ्यं भवेत् तत्तु नास्ति अस्माकं पार्श्वे, तथापि वाचा एव यथाशक्ति यथासाध्यम् एतेषां महानुभावानां स्वागतं कुर्मः। तथा च अस्मिन् कार्यक्रमे ये केचन अत्र बद्धाः वर्तन्ते भागं गृहीतवन्तः सन्ति तेषां सर्वेषां स्वागतं वर्तते। यत् एते खलु अस्माकं महाविद्यालयस्य कार्यक्रमस्य शोभां वर्धयन्ति। तदर्थम् एतेषां सर्वेषां सहभागिनां स्वागतं स्वपक्षतः महाविद्यालय पक्षतः प्राचार्य पक्षतः सर्वेषां पक्षतः भूयो भूयः स्वागतं कुर्मः। अहम् अधिकं समयं न स्वीकरिष्यामि यतोहि अद्यतनीयाः ये वर्तन्ते व्याख्यातारः व्याख्यानदातारः ते तु किं कथयन्ति एतेषां विषये। एते तु अध्ययनस्य शिक्षायाः यानि कानि क्षेत्राणि वर्तन्ते तेषु सर्वेषु क्षेत्रेषु पारंगताः वर्तन्ते। अतएव तेषामेव महानुभावानां व्याख्यानं वयं श्रोष्यामः इत्युक्त्वा अहं विरमामि। भूयो भूयः धन्यवादः राघव झा प्रियाय। सम्प्रति अस्माकं विश्वविद्यालयेन एतादृशः कार्यक्रमः कल्पितः वर्तते। तत्र बहुशः वीराः एतादृशाः सन्ति ये तु संस्कृतज्ञाः आसन्। तेषाम् एव सत्प्रयासेन अस्माकं भारतदेशः स्वतन्त्रतां प्राप्तवान्। अतः तेषां सर्वेषां वीराणां विषये ये विशिष्टाः विद्वांसः व्याख्यानं दास्यन्ति तेन वयं लाभान्विताः भवामः। तत्क्रमे एव
अद्य अस्माकं गुरुवर्याः मार्गदर्शका केंद्रीय कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालयस्य कुलपतिवर्याः इदानीम् उपस्थिताः सन्ति अस्माकं समक्षम्। अतः निवेदयामि यत् ते स्वकीयेन व्याख्यानेन अस्मान् अलङ्कुर्वन्तु। ॐ शास्त्रोदञ्चनमतीनामपि मनसि सतां भ्रान्तिमुत्पादयन्ति ज्ञातोपस्थापयन्ति परदुरधिगमं वाञ्छितार्थं विशिष्टं निर्णीता द्वापरर्षि प्रबलनिगदिता श्रीयमाणा सुदेवीः शक्तिर्नित्या सदा सा जयति बहुगुणा वर्तमाना समस्ते। अत्र व्याख्यानमाला संसदि समुपस्थिताः तत्र भवन्तः विद्या विद्योतितान्तःकरणाः व्याकरणशास्त्रधुरीणाः एतद् जगदीश नारायण ब्रह्मचर्याश्रमादर्श संस्कृत महाविद्यालयस्य प्राचार्याः डॉक्टर सदानन्दः महोदयाः अनेके महान्तः विद्वांसः अत्रत्याः ख्यातयशसः अध्यापकाः छात्राश्च। भारतवर्षम् अस्माकं स्वतन्त्रं वर्तते, स्वातन्त्र्यं लब्धम् अस्माभिः, किन्तु तत्र स्वातन्त्र्यलब्धये पारतन्त्र्यनिवृत्तये येषां वीराणां योगदानं वर्तते ते अवश्यं स्मरणीयाः सन्ति, वन्दनीयाः सन्ति। तत्र समेषां योगदानं वर्तते, पुरुषाणां महिलानां सर्ववर्गीयाणां योगदानं वर्तते। तेषु संस्कृतज्ञानाम् अपि स्वातन्त्र्य लब्धये योगदानं वर्तते। स्वातन्त्र्यवीराः संस्कृतज्ञाः स्मरणीयाः, वन्दनीयाः। एतद्विषये किमपि उच्यते, यतोहि इयं व्याख्यानमाला संस्कृतज्ञ स्वातन्त्र्यवीर स्मृति व्याख्यानमाला वर्तते। भारतवर्षस्य स्वतन्त्रतायै प्रतिग्रामं प्रतिक्षेत्रं योगदानं वर्तते पंडितानां। पंडिताः अनेक प्रकारेण अत्र स्ववीर्यं प्रकाशितवन्तः। तेषामेव प्रसादेन अधुना वयं स्वतन्त्राः स्मः। तेषां स्वातन्त्र्यवीराणां संस्कृतज्ञानाम् अवदानं वर्तते यत् ते स्वातन्त्र्यान्दोलने भागं गृहीतवन्तः, अथ च स्वसाहित्यद्वारा प्रचुरतया स्वातन्त्र्यस्य समर्थनं कृतवन्तः। स्वातन्त्र्यलब्धये पारतन्त्र्यनिवृत्तये तेषाम् आङ्ग्लानाम् उपरि आक्षेपः कवितारूपेण प्रचरति। तेषां ये स्वतन्त्रतायै हुतात्मानः सञ्जाताः तेषां संरक्षणाय पंडितानां योगदानं वर्तते। एतत् सन्दर्भे अस्माभिः उच्यते यत् अस्माकं ग्रामे, अस्माकं परिसरे ये संस्कृतज्ञाः योगदानं कृतवन्तः तेषां चर्चा अवश्यम् अत्र कर्तव्या। यतोहि स्वस्वक्षेत्रे पंडितानाम् अवदान विषये यदि चर्चा क्रियते, स्मरणं क्रियते, तर्हि महान् ग्रन्थः सम्भवति। तत्र सर्वप्रथमं मम ग्रामः दीपग्रामः वर्तते। मिथिलायां मधुबनीमण्डलान्तर्गतं वर्तते दीपग्रामः। तत्र महद् योगदानं पंडितानां वर्तते। तत्र स्वातन्त्र्यात् पूर्वं विंशशताब्द्याः आरम्भे नीलक्षेत्रकराः, नीलक्षेत्रे दण्डिताः ये कृषकाः, तेषां विषये अत्याचारः आङ्ग्लानां भवति स्म। तत्सन्दर्भे अस्माकं पूर्वजाः पंडित गौरीनाथ झा महानुभावाः, पंडित श्यामसुन्दर मिश्र महानुभावाः आन्दोलनं कृतवन्तः। ये संस्कृतज्ञाः आसन्
पंडित श्याम सुंदर मिश्रः भागवत मर्मज्ञः तथापि ते आंग्लानां विरोधे स्वरं विस्तृतवन्तः। अथ च तेषां सहयोगेन अत्र क्षेत्रात् नीलक्षेत्रात् नीलपादपाः उत्पाटिताः। तद्विषये ते महानुभावाः दण्डिताः अपि, तथापि आंग्लानां विरोधं कृतवन्तः। 1942 वर्षे स्वातन्त्र्यान्दोलनं बृहद्रूपेण जातं। तत्र दीपग्राम वास्तव्यानाम् अतीव योगदानं वर्तते। अत्रत्याः वैद्यप्रवराः श्रीकृष्णमिश्र महोदयाः आंग्लानां विरोधं कृतवन्तः। तत्र अंचल कार्यालये गत्वा उद्घोषं कृतवन्तः यत् आंग्लाः बहिर्गच्छन्तु इति। तत् दण्डरूपेण सम्पूर्ण ग्रामो दग्धः आंग्लैः। ते गृहविहीनाः जाताः। दहन समये सर्वे प्रपलाज्य आम्रवाटिकायां शरणं गृहीतवन्तः। तत्र ये प्रमुखाः येषां गृहाः दग्धाः ते आसन् वैदिकप्रवराः पंडित असरफी मिश्र महोदयाः, पुरोहितप्रवराः पंडित बच्चा मिश्र महोदयाः, पंडित शोभा मिश्र महोदयाः, वैदिक नीरस झा महोदयाः, पौराणिकाः बालाजी मिश्र महोदयाः, कमलाकांत मिश्र महोदयाः एवं रमाकांत मिश्र महोदयाः एतेषां गृहदाहः सञ्जातः। तथापि ते स्व प्रवचनेन स्वसान्त्वनेन ग्रामीणान् बोधितवन्तः। इत्येवं प्रकारेण तेषां साहसस्य वर्णनं किं करणीयं। किंच एकः पक्षः वर्तते यत् अस्माकं ग्रामे संस्कृत विद्यालयः संस्कृत पाठशाला वर्तते। तत्र पंडिताः गुप्त रूपेण सूचनां संकलयन्ति स्म। गुप्त रूपेण तत्र आंदोलनकारिणः प्रक्षिप्ताः भवन्ति स्म। तत्र लुक्कायिताः सन्तः कार्यक्रमान् सञ्चालयन्ति स्म। इत्थं स्वातन्त्र्यान्दोलनकारिणां सूचना केन्द्रं संस्कृत विद्यालयः आसीत्। तत्र श्रीकृष्ण मिश्र महोदयाः प्रपलाज्य नेपालं गतवन्तः आत्मानं गोपयितुं। तत्र नेपाले शरणं गताः आसन् जयप्रकाश नारायण महोदयाः, कर्पूरी ठाकुर महोदयाः इत्यादयः। तेषु पंडित श्रीकृष्ण मिश्राः अपि आसन्। एवं प्रकारेण स्वगृहं परित्यज्य नेपालं गतवन्तः, स्वविद्यालयम् आगतवन्तः, स्वगृहं गतवन्तः। एवं क्रमे ते निगृहीताः आंग्ल सैनिकैः, कारागार यातनां भुक्तवन्तः। तथापि स्वातन्त्र्यान्दोलने स्ववीर्यं न त्यक्तवन्तः। स्ववीरतया तथैव यशस्विनः जाताः। येषां साहसबलेन अनेके असंस्कृतज्ञाः अपि आन्दोलनकारिणः सहित सहकर्मीभूताः आसन्। एवं वीरगाथा तेषाम् अतीव प्रशंसनीया वर्तते। ते स्वातन्त्र्ये लब्धे सति देशे किमपि न प्राप्तवन्तः, तथापि प्रसन्नाः दृष्टाः। 20 वर्षपूर्वं ते जीवन्ति स्म, किन्तु तेषां हृदि सन्तोषः आसीत् यत् अस्माकं प्रयासः सफलीभूतः, देशः स्वतन्त्रः वर्तते इति।
तत्रैव क्रमे आंदोलनकारीरूपेण पंडित घनदत्त झा महाशयाः विद्यालये अध्यापकाः आसन्। तेषाम् उपरि विपत्तिः आगता। आङ्ग्लसैनिकाः खेदितवन्तः, तथापि ते आंदोलनं कृतवन्तः घनदत्त झा महानुभावाः। एवं पंडित रविकांत मिश्र महानुभावाः, येषां गृहाः दग्धाः, तेपि स्वातन्त्र्यान्दोलने भागं गृहीतवन्तः। तत्र वीरगाथा तेषाम् अस्माभिः स्वातन्त्र्यक्रान्तिः इति नाटके वर्णितं वर्तते। इति गाथा वर्तते दीपग्रामवासिनां। प्रतिवेशिग्रामेषु अपि अनेके आन्दोलनकारिणः संस्कृतज्ञाः आसन्। यथा ऊनविंशतिशताब्दस्य प्रारम्भकाले पंडित चेतनाथ झा महानुभावाः सरिसव नवटोल ग्रामवासिनः आसन्। ते कांग्रेस सदस्यतां गृहीतवन्तः, अथ च स्वकवितया स्वधैर्येण स्वसाहाय्येन तत्र वीरतां प्रदर्शितवन्तः। तेषां चेतनाथ झा महानुभावानां भृङ्गदूत टीका वर्तते, अतीव स्फीता वर्तते। गंगानंद महामहोपाध्याय आसन्, तेषां भृङ्गदूत काव्यं वर्तते। तदुपरि चेतनाथ झा महानुभावानां व्याख्या वर्तते। अथ च यात्रा संस्मरणं वर्तते, जगन्नाथपुरी यात्रा। एवं प्रकारेण साहित्यकाराः आसन्, संस्कृतज्ञाः आसन्, संस्कृते ग्रन्थं लिखितवन्तः, किन्तु स्वातन्त्र्ये वीरतां प्रदर्शितवन्तः ते आरम्भकाले। पश्चात् आन्दोलने स्वातन्त्र्यात् पूर्वं ऊनविंशतिशतद्विचत्वारिंशत्तमे वर्षे यत्र कुत्रचित् सर्वे आन्दोलनं कृतवन्तः, तत्र संस्कृतज्ञाः अपि गतवन्तः। यथा पंडित शान्तिनाथ झा महानुभावाः सेतु भेदने मार्गावरोधने आन्दोलनं कृतवन्तः। यद्यपि ते BA उपाधिधारिणः आसन्, किन्तु प्रारम्भिकी शिक्षा तेषां संस्कृते एव आसीत्। अतएव संस्कृतज्ञाः आसन्। शान्तिनाथ झा प्रख्यात स्वतन्त्रता सेनानी रूपेण सरिसवपाही परिसर मध्ये परिगण्यन्ते, तेषाम् अवदानं वर्तते। अथ च अस्माकं कविवराः पंडित श्यामानंद झा महानुभावाः लालगंज ग्रामवासिनः आसन्। तेषां काव्ये आंग्लान् प्रति घृणा, वितृष्णा, तेषां भर्त्सना तेषां काव्ये उपलभ्यते। एवं प्रकारेण काव्य माध्यमेन श्यामानंद झा महोदयेन स्वातंत्र्य वीरता प्रदर्शिता वर्तते। अथ च अस्माकं परम गुरवः आसन् पंडित मधुसूदन मिश्र महोदय महानुभावाः, भट्टपुरा ग्रामवासिनः। ते विशुद्ध कांग्रेसीनः आसन्। स्वदेशीय वस्त्र परिधानं, स्वदेशीय वस्त्राणाम् आदरः, विदेशीय परित्यागः, तेषां यत्र तत्र गत्वा भाषणं, सभासु भाषणं, आंग्लानां तेन कोपभाजनं जाताः। पंडित मधुसूदन मिश्र महानुभावाः, तेषां भाषणेन सहस्रशः जनाः उत्प्रेरिताः आन्दोलनाय। एवं वीरता तेषाम् आसीत्। सामान्य पंडित सरिसव संस्कृत पाठशालायाम् अध्यापकाः आसन्, किन्तु ते स्वभाषणेन स्वातन्त्र्यान्दोलनं जागरितवन्तः। एवं प्रकारेण यत्र तत्र पंडितानाम् अवदानं वर्तते। पंडित गोविंद झा महानुभावाः सहपूर्वास्तव्याः अधुना शताधिकवर्षीयाः जीवन्ति। ते सेतुभञ्जने, मार्गावरोधने, आंग्लानाम् आगमनाय मार्गावरोधने क्रान्तौ भागं गृहीतवन्तः। अथ च स्वकाव्यैः स्वरचनया आन्दोलनं समर्थितवन्तः। तेषां महानुभावानाम् अष्टाध्याय्याः
विस्तृता हृद्या व्याख्या भाष्य रूपेण विवृता वर्तते। कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालयतः प्रकाशिते तस्मिन् ग्रन्थे अद्भुत प्रकारेण बोधन क्षमता वर्तते तस्मिन् ग्रन्थे। यतोहि सामान्यतया अष्टाध्याय्याः व्याख्या क्रियते, महाभाष्यस्य आशयः, शब्दकौस्तुभस्य आशयः इत्यादि वर्ण्यते, किन्तु तेषां ग्रन्थस्य वैशिष्ट्यं वर्तते यत् भारतीयाः किं कथयन्ति, पाश्चात्याः एवं विषये किं कथयन्ति। यतोहि ज्योतिषशास्त्रे भारतीयानां सहैव पाश्चात्यानां जवनानां मतम् अपि गृहीतं वर्तते। ये जवनाः उत्कृष्ट शास्त्रीय तत्त्वं वदन्ति तेषां मतस्य उल्लेखः भवति, किन्तु व्याकरणशास्त्रे ये पाश्चात्याः कथितवन्तः, ज्ञानं कथितवन्तः, सूक्ष्म तत्त्वं प्रकाशितवन्तः, तेषाम् अग्रहणं क्रियते, किन्तु हृद्या व्याख्यायां तेषामपि मतस्य उल्लेखः इति महद्वैशिष्ट्यं वर्तते पंडित गोविंद झा महानुभावानां। संस्कृतज्ञाः किन्तु आन्दोलने वीरतां प्रदर्शितवन्तः स्वातन्त्र्य संग्रामे, तेषां महद् योगदानं वर्तते, तेषां यशश्चकास्ति। यतोहि तत्प्रभावेण तदानीन्तनाः युवकाः संगठिताः सुसंगठिताः आन्दोलनं कृतवन्तः। तेषाम् आन्दोलन प्रभावेणैव अस्माकं राष्ट्रं स्वतन्त्रं जातम्। एवं प्रकारेण पंडितानां, पंडित गोविंद झा महानुभावानां महद् अवदानं वर्तते। तेषाम् अस्माकं गुरवः आसन् जयदेवपट्टी ग्राम वास्तव्याः पंडित रामेश्वर मिश्र महानुभावाः। पंडित रामेश्वर मिश्र महानुभावानाम् अवदानं वर्तते यत् तेषां भाषणेन, तेषां ग्रन्थेन जनाः प्रभाविताः, स्वातन्त्र्यं लब्धवन्तः। अथ च ते महानुभावाः स्वातन्त्र्यानन्तरं विधानसभायाः कृते से संघर्षं कृतवन्तः, तत्र नामाङ्कनं कृतवन्तः, पराजिताः भवन्तु नाम, किन्तु ते तथा तत्र गतवन्तः। तेषां स्वातन्त्र्यान्दोलने वीरता प्रकाशिता। ते महान्तः योद्धारः आसन्। यतोहि तेषां ओजस्वी भाषणं श्रुत्वा सहस्रशः जनाः आन्दोलिताः, आन्दोलने समर्पिताः, स्वस्ववृत्तिं विहाय तत्रैव समर्पिताः, स्वात्मानं निपातितवन्तः। एवं प्रकारेण संस्कृतज्ञाः तेपि वन्दनीयाः सन्ति। तेषाम् अस्माकं दरभंगायां चंद्रनाथ मिश्र अमर महोदयाः कविवर्जाः पंडिताः, तेषां कवित्वं कवित्वरूपेण, केवलं कवित्वरूपेण स्वातन्त्र्यान्दोलने भागं गृहीतवन्तः। तेषां कवितां श्रुत्वा जनेषु राष्ट्रभावना जागरिता जाता। एवं प्रकारेण अस्माकं विद्वांसः, संस्कृतज्ञाः, महान्तः मनीषिणः, अथ च ये बोद्धारः, महात्मानः किं स्वरूपेण कार्यं कृतवन्तः इति गणयितुं न शक्यते, किन्तु पंडिताः तत्र क्वचित् प्रच्छन्नरूपेण, क्वचित् व्यक्तरूपेण, क्वचित् संघर्षरूपेण, क्वचित् स्वरचनया स्वातन्त्र्यान्दोलनं वर्धितवन्तः। तेषाम् आन्दोलनस्य प्रभावः वर्तते, आन्दोलनस्य प्रभावः वर्तते यत् अधुना राष्ट्रं स्वतन्त्रं जातं वर्तते। अस्माकं साहित्यशास्त्रे नवरस प्रदर्शनं क्रियते। तत्र एको रसः वीरः रसः वर्तते। वीरो रसः पंडितेषु बहुधा द्रष्टुं शक्यते। अस्माकं गुरवः आसन् वीररसरूपेण वीरतया भाषणं कुर्वन्ति स्म, सभा स्तब्धा जाता भवति स्म। अस्माकं राष्ट्रे यत् आन्दोलनं जातं स्वातन्त्र्याय, तत्र न केवलं सामान्यजनानां, न केवलं आङ्ग्लशिक्षितानाम्, अपितु भारतीयरीत्या
पाण्डित्यमण्डितानां विदुषाम् अपि महद् योगदानं वर्तते। तेषां वीरगाथा यदि वर्ण्यते तर्हि एकं महाकाव्यं भवितुमर्हति, अनेकानि महाकाव्यानि भवितुमर्हन्ति। आवश्यकता वर्तते यत् प्रतिक्षेत्रं यदि एतद्विषये विषयसङ्कलनं क्रियते, विदुषां गाथायाः चर्चा क्रियते, लिख्यते, तर्हि तेषां, यतोहि ते निस्वार्थभावेन यशः अलब्ध्वैव कार्यं कृतवन्तः। एतेन कार्येण मम यशः स्यात्, मम धनं स्यात् इति लक्ष्यं नासीत्। राष्ट्रहितार्थं ते समर्पिताः। राष्ट्रस्य हितं सर्वेषां हितं, राष्ट्रहितमेव सर्वोपरि मन्यन्ते स्म ते। अतः तेषां यशोगाथा अविच्छिन्नधारया अधुना प्रचलति, सा धारा प्रचलेत्। तेषां हार्दभावनायाः, तेषां कृत्यस्य, तेषाम् अवदानस्य उल्लेखः पृथक् रूपेण स्वतन्त्रग्रन्थरूपेण कर्तुं शक्यते। अस्माकं ग्रामे ये अन्येपि असंस्कृतज्ञाः अपि ये आसन्, तेषां सम्बलं संस्कृतज्ञाः। यतोहि सर्वेषां संस्कृतपाठशाला सर्वेषां केन्द्रम् आसीत्। तत्रैव आगत्य गुप्तमन्त्रणां कुर्वन्ति स्म। तत्र अस्माकं गुरवः पंडित तेजनाथ झा महानुभावाः, पंडित कंजनाथ झा महानुभावाः, अथ च पंडित गौरीकांत मिश्र महानुभावाः, त्रयः विद्वांसः तत्र साक्षिणः यत् अर्धरात्रौ निशीथे ये स्वातन्त्र्यान्दोलनकारिणः गुप्तरूपेण तत्र विद्यालये आगच्छन्ति स्म, तेषां भोजनावासादि व्यवस्था तैः क्रियते स्म। आचार्य तेजनाथ झा महानुभावाः तत्र अतीव योगदानेन, अतीव हार्दभावेन तान् प्रति सचेतसः आसन्। सर्वेषां संरक्षणं यथा भवेत्, गुप्तरूपेण तेषाम् आगमनस्य सूचना कुत्रापि न गच्छेत्, अथ च सर्वत्र किं कार्यं कुत्र कुत्र जातं सर्वविषयक संवाद संग्रहार्थं पंचशाः छात्राः नियोजिताः। ये वृद्धाः अपि आसन्, ते छात्ररूपेण तत्र नामाङ्किताः। अस्माकं दृष्टम् आसीत् यत् तत्र वृद्धाः छात्राः वृद्धाः कथं सन्ति तत्र इति न ज्ञातं मया, किन्तु पश्चात् ज्ञातं यत् ते वृद्धाः छात्राः गुप्तचराः आसन्। विद्यालयस्य गुप्तचराः विविध स्थानतः तत्र समाचारं संगृह्य ते आगच्छन्ति स्म। सम्पूर्ण देशस्य, सम्पूर्ण अञ्चलस्य वार्ता तत्र संगृहीता विद्यालये भवति स्म। विद्यालयम् एव केन्द्रीभूतम् आसीत्, विद्यालयम् एव तत्र सर्वविध संरक्षणस्य सम्बलम् आसीत् इति संस्कृतज्ञानां यशोगाथा आचन्द्र दिवाकरं तत्र सुरक्षितं वर्तते। अस्माकं राष्ट्रे अनेके ये महान्तः नेतारः, तेषु अपि संस्कृतज्ञाः आसन्, संस्कृतज्ञाः भवन्ति, अधुनापि सन्ति संस्कृतज्ञाः, अल्परूपेण एव किन्तु संस्कृतज्ञाः सन्ति। तद्दिने अपि यशः श्रेयः अन्येषां भवतु वा तत्र आग्रहः नासीत्। ममैव श्रेयः भवेत् इति पण्डितानां ध्येयः नासीत्, अपितु ते सर्वे इदमेव निश्चितवन्तः यत् राष्ट्रहितम् अस्माकं कृत्यं वर्तते। अस्माकं यशः भवतु, अयशः भवतु, क्लेशः भवतु, यद्भवतु, किन्तु तत्र राष्ट्रहिताय आत्मा समर्पणीयः। तेषु कतिपये हुतात्मानः सञ्जाताः, कतिपये कारागारयातनां लब्धवन्तः, कतिपये गृहविहीनाः जाताः, तथापि राष्ट्रसेवां कृतवन्तः। एतेन तेषां वीरत्वं, तेषां शूरता प्रकटिता भवति। अस्माकं राष्ट्रे अस्माकं
जनपदे अस्माकं ग्रामे प्रतिग्रामं पण्डितानाम् अवदानं वर्तते। संस्कृतज्ञाः एवमेव महान्तः सन्ति, तेषां यशश्च कास्ति। अस्माकं स्वातन्त्र्यप्राप्तौ तेषां येषां योगदानं वर्तते पण्डितानां, ते वीरप्रवराः महान्तो वीराः स्मरणीयाः वन्दनीयाः अथ च सततं स्मरणीयाः सन्ति। एतेषां गाथा महती गाथा वर्तते। गाथायाः चर्चा सर्वत्र भवितुमर्हति, किन्तु ये तादृशाः सन्ति, तादृशं कर्म कुर्वते कृतवन्तः, तान् प्रति सप्रणामं श्रद्धाञ्जलिं समर्पये इत्येव उक्त्वा भूरिशः प्रणामामि यत् एतादृशं व्याख्यानं तेभिः कृतम्। इतः पूर्वं यदा एतस्य कार्यक्रमस्य विषये अहं श्रुतवान्, तदा मनसि एतादृशस्य व्याख्यानस्य जिज्ञासा अपि न आगता। परम् इदानीम् एतादृशं व्याख्यानं श्रुत्वा तादृशानां महान्तो वीराणां विषये चर्चां श्रुत्वा हृदि बहु सन्तोषः जातः। कथं तु इतः पूर्वं महात्मा गान्धी विषये, चन्द्रशेखर आजाद विषये सर्वेपि जनाः शृण्वन्ति, परम् अद्य ये वीराः चर्चिताः गुरुवर्यैः, ते इतः पूर्वम् अस्माभिः न श्रुतम्। अतः भवताम् एतादृशेन व्याख्यानेन वयम् आत्मानं धन्यं मन्यामहे। सर्वप्रथमं केन्द्रीय संस्कृत विश्वविद्यालयस्य ये कुलपति धन्यवादार्हः सन्ति। परन्तु एतादृशस्य व्याख्यानस्य यदि आयोजनं न क्रियते, न भवति चेत् वयं तु एतादृशं व्याख्यानं न श्रुतवन्तः, तदा एतादृशः लाभः अपि न भवेयुः। अस्माकं ये गुरुवर्याः इदानीं व्याख्यानं कृतवन्तः, तेषां कृते भूरिशः प्रणामाञ्जलिं समर्पयामि। धन्यवादं दातुं तादृशी योग्यता नास्ति मम पार्श्वे। अतः परं कार्यक्रमस्य ये अध्यक्षवर्याः सन्ति, अस्माकं गुरुवर्याः, येषां सत्प्रयासेन अस्माकं महाविद्यालयः प्रतिदिनं शुक्लपक्षीय शशि इव वर्धमानः वर्तते, तेषां सत्प्रयासेन, तेषां मार्गदर्शनेन एतादृशः कार्यक्रमः सफलतया सर्वदा आयोज्यन्ते। अतः तान् अनुरुन्धे यत् ते स्वकीयम् आध्यक्षीयं व्याख्यानं प्रस्तोष्यति। आध्यक्षीयं व्याख्यानं प्रस्तोतुं विनिवेदयामि। अस्माकं काचिदन्या जगदुपरि समुद्भूत
महामान्य केंद्रीय संस्कृत विश्वविद्यालय कुलपतयः यशस्विनः प्रोफेसर श्रीनिवास बरखेड़ी महाभागा आदर्श निदेशक मुरली कृष्णन महाभागा अत्र व्याख्यान विशिष्ट व्याख्यान दातारः श्रद्धेया कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालयस्य कुलपतयः प्रोफेसर शशिनाथ झा महाभागा महाविद्यालये समुपस्थिता राघव कुमार झा महाभागा डॉक्टर रमेश कुमार झा महाभागा अत्र मंच संचालका पंडित रूपेश कुमार झा महाभागा अत्र वर्तते डॉक्टर संगीत कुमार झा सोनी कुमारी महोदया अत्र महान प्रमोदावसरः अद्य समारब्धः अस्माभिः यतो हि एतेषां विशिष्ट कुलपतीनां सत्प्रयासेन इयं व्याख्यानमाला समायोजिता जातो सदैव समादरणीया भविष्यति। इतः पूर्वं न केनापि कुलपतिना एतद् महत् कार्यं श्लाघनीयं कार्यं कृतम्। आदर्श महाविद्यालय विषयेपि एभिर्महानुभावैः सत्प्रयासः क्रियते। एतदर्थम् एतेषां विशिष्ट विदुषां हार्दं स्वागतं व्याहरामि। अत्र व्याख्यानं विशिष्ट व्याख्यानं श्रीमतां कुलपतिवर्याणां प्रोफेसर शशिनाथ झा जी महाभागानां विशिष्टं व्याख्यानं श्रावं मोमुद्यते में ये भी महानुभावैः प्रशासनिक कार्य व्यस्ततया कृपानुमति प्रदत्ता विशिष्ट भाषणाय एतदर्थं सांजलिं कार्तज्ञं वयं प्रकटयामः। अत्र विशेषेण न किमपि कथनीयं जत्तु पूरा यादृशी पाठ्यग्रन्थे परीक्षा प्रणाल्यां निर्धारिता वर्तते सा न समीचीना। यतो हि मे काले मतमनुसृत्य कांग्रेस दलेन सर्वत्र जवाहरलाल नेहरू प्रभृतीनां चर्चा कृता, किंतु एतैः विशिष्ट कुलपतिभिः सावरकर पूरा गोडसे हेतवे भारतवर्षे प्रक्रिया समारब्धा। स्वातंत्र्य बेलायां संस्कृतज्ञाः काव्यं रचयामासु। काव्यं तत्र भगत सिंह बटुकेश्वर, बाल गंगाधर तिलक, विनोबा भावे, विनायक राव सावरकर, खुद्दीराम बोस प्रभृतीनां चरित काव्यम् अस्माभिः श्रूयते। अत्र स्वातंत्र्य समये अनेके विशिष्ट विद्वांसः अत्र गौरव रूपेण
काव्यम रचयामासु अमी भारतीयान कुसुमान न शिष्यन्ति जे तर्जनी दर्शनेन। अत्र विशेषेण देशः प्रताप जन्मा अहतेन माघातम् इति केचन हुतात्मनः तत्काले आसन तेषां विशिष्ट परिचय रूपेण समग्र भारतीया ज्ञातुं शक्नुवन्ति। एतदर्थं सर्वप्रथमं कुलपतिं प्रोफेसर श्रीनिवास बरखेड़ी महाभागान सादरं वन्दामहे। अतः परम पुनः पुनः कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालय कुलपति प्रोफेसर शशिनाथ झा महाभागान श्रद्धया स्तवीमि जे अत्र ऑनलाइन माध्यमेन विशिष्ट व्याख्यानं मैथिल पंडितानां कृतम्। एतदर्थं कार्तज्ञं प्रकटयामि। अतः इति कथयित्वा पुनः पुनः जे केचन समुपस्थिताः विद्वांसः वर्तन्ते तेभ्यः अत्र स्वागतं तान् पुनः स्वागतं वयं कुर्मः। अतः धन्यवाद ज्ञापनस्य या प्रक्रिया वर्तते सा प्रक्रिया तु मया कृता एव। पुनरपि भूयो भूयः एकदा अहं पुनरहं एकवारं धन्यवादान् ज्ञापयामि। कालिदासस्य वचनं वर्तते भूयो भूयः इति कथयित्वा विरमा सभेयं समाप्ता संज्ञा। अतः कार्तज्ञं प्रकटयति। अद्यतनीयः कार्यक्रमः तत्र अध्यक्षेण भाषणेन पूर्णतां गता। अन्ते शान्तिपाठेन एतस्य कार्यक्रमस्य अवसानं भविष्यति। शान्तिपाठः। हरि ओम शांति शांति बोधया शांति वनस्पतया शांति देवा शांति ब्रह्म शांति सर्वं शांति शांति देव शांति सामा शांति अंदर